ओम नमः ओंकार धाम तीर्थ में प्रतिष्ठित श्री क्षेत्रपाल वीर के आशीर्वाद की कृपा आप पर बनी रहे, इसलिए आज से 30 दिनों तक लगातार श्री क्षेत्रपाल वीर के मंत्र मैं आपको देने जा रहा हूँ। ओम सिद्धम सिद्धम श्री क्षेत्रपाल वीर नमः। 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 इस मंत्र को 5 मिनट तक रोज सुने। श्री क्षेत्रपाल वीर के आशीर्वाद की कृपा आपकी ऑरा में, आपकी ऊर्जा में और आपकी मनोकामना सिद्धि में प्रविष्ट हो, ऐसा मेरा आशीर्वाद है। ओम नमः, ओम नमः, ओम नमः।